श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 33 सर्गः। सीतां तु मोहितां दृष्ट्वा सरमानामराक्षसी आससादाथ वैदेहीं प्रियां प्रणयिनीं सखीम्। मोहितां राक्षसेन्द्रेण सीतां परमदुःखिताम् आश्वासयामास तदा सरमा मृदुभाषिणी। सा हि तत्र कृता मित्रं सीतया रक्ष्यमाणया रक्षन्ती रावणादिष्टा सानुक्रोशा दृढव्रता। सा ददर्श ततः सीतां सरमा नष्टचेतनाम् उपावृत्योत्थितां ध्वस्तां बडबामिव पांशुलाम्। तां समाश्वासयामास सखी स्नेहेन सुव्रता समाश्वसि वैदेहि मा भूत् ते मनसो व्यथा। उक्ता यद्रावणेन त्वं प्रत्युक्तं च स्वयं त्वया सखी स्नेहेन तद्भीरो मया सर्वं प्रतिश्रुतम्। लीनया गगने शून्ये भयमुत्सृज्य रावणात् तव हेतोर्विशालाक्षी न हि मे जीवितं प्रियम्। स सम्भ्रान्तश्च निष्क्रान्तः यत्कृते राक्षसाधिपः तच्च मे विदितं सर्वम् अभिनिष्क्रम्य मैथिली। न शक्यं सौप्तिकं कर्तुं रामस्य विदितात्मनः वधश्च पुरुषव्याघ्रे तस्मिन् नैवोपपद्यते। न त्वेव वानरा हन्तुं शक्याः पादपयोधिनः सुरा देवर्षभेणेव रामेण हि सुरक्षिताः। दीर्घवृत्तभुजः श्रीमान् महोरस्कः प्रतापवान् धन्वी संहननोपेतः धर्मात्मा भुवि विश्रुतः। विक्रान्तो रक्षिता नित्यम् आत्मनश्च परस्य च लक्ष्मणेन सह भ्रात्रा कुलीनो नयशास्त्रवित्। हन्ता परबलौघानाम् अचिन्त्यबलपौरुषः न हतो राघवः श्रीमान् सीते शत्रुनिबर्हणः। अयुक्तबुद्धिकृत्येन सर्वभूतविरोधिना इयं प्रयुक्ता रौद्रेण मायाविदा त्वयि। शोकस्ते विगतः सर्वः कल्याणं त्वाम् उपस्थितं ध्रुवं त्वां भजते लक्ष्मीः प्रियं प्रीतिकरं शृणु। उत्तीर्य सागरं रामः सह वानरसेनया सन्निविष्टः समुद्रस्य तीरमासाद्य दक्षिणम्।
दृष्टो मे परिपूर्णार्थः काकुत्स्थः सह लक्ष्मणः सहितैः सागरान्तस्थैः बलैस्तिष्ठति रक्षितः अनेन प्रेषिता ये च राक्षसा लघुविक्रमाः राघवस्तीर्ण इत्येव प्रवृत्तिस्तैरिहाहृता स तां श्रुत्वा विशालाक्षि प्रवृत्तिं राक्षसाधिपः एष मन्त्रयते सर्वैः सचिवैः सह रावणः इति ब्रुवाणा सरमा राक्षसी सीतया सह सर्वोद्योगेन सैन्यानां शब्दं शुश्राव भैरवम् दण्डनिर्घातवादिन्याः श्रुत्वा भेर्या महास्वनम् उवाच सरमा सीताम् इदं मधुरभाषिणी सन्नाहजननी ह्येषा भैरवा भीरुभेरिका भेरीनादञ्च गम्भीरम् शृणुतो यदनिस्वनम् कल्प्यन्ते मतमातङ्गाः युज्यन्ते रथवाजिनः हृष्यन्ते तुरगारूढाः प्रासहस्ताः सहस्रशः तत्र तत्र च सन्नद्धाः सम्पतन्ति पदातयः आपूर्यन्ते राजमार्गाः सैन्यैरद्भुतदर्शनैः वेगवद्भिः नदद्भिश्च तोयौघैरिव सागरः शस्त्राणां च प्रसन्नानां चर्मणां वर्मणां तथा रथवाजिगजानां च भूषितानां च रक्षसां प्रभां विसृजतां पश्य नानावर्णां समुत्थिताम् वनं निर्दहतो घर्मे यथारूपं विभावसोः घण्टानां शृणु निर्घोषं रथानां शृणु निस्वनं हयानां हेषमाणानां शृणु तूर्यध्वनिं यथा उद्यतायुधहस्तानां राक्षसेन्द्रानुयायिनां सम्भ्रमो रक्षसामेषः तुमुलो रोमहर्षणः श्रीस्त्वां भजति शोकघ्नी रक्षसां भयमागतम् रामः कमलपत्राक्षः दैत्यानामिव वासवः विनिर्जित्य जितक्रोधः त्वामचिन्त्य पराक्रमः रावणं समरे हत्वा भर्ता त्वाधिगमिष्यति विक्रमिष्यति रक्षस्सु भर्ता ते सह लक्ष्मणः यथा शत्रुषु शत्रुघ्नः विष्णुना सह वासवः आगतस्य हि रामस्य क्षिप्रम् अङ्कगतां सतीम् अहं द्रक्ष्यामि सिद्धार्थां त्वां शत्रौ विनिपातिते अश्रूण्यानन्दजानि त्वं वर्तयिष्यसि शोभने समागम्य परिष्वज्य तस्योरसि महोरसः
अचिरान्मोक्ष्यते सीते देवि ते जघनं गतां धृतामेतां बहून्मासान् वेणीं रामो महाबलः तस्य दृष्ट्वा मुखं देवि पूर्णचन्द्रमिवोदितं मोक्ष्यसे शोकजं वारि निर्मोकमिव पन्नगी रावणं समरे हत्वा न चिरादेव मैथिली त्वया समग्रहा प्रियया सुखार्हो लप्स्यते सुखम् समागता त्वं वीर्येण मोदिष्यसि महात्मना सुवर्षेण समायुक्ता यथा सस्येन मेदिनी गिरिवरमभितोऽनुवर्तमानः हय इव मण्डलमाशु यः करोति तमिह शरणमभ्युपैहि देवं दिवसकरं प्रभवो ह्ययं प्रजानाम् इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 33 सर्गः।